नमामि शंभुं पुरुषं पुराणं नमामि सर्वज्ञं पारभावं नमामि रुद्रं प्रभुमाक्षयं तं नमामि सर्वं शिरसा नमामि नमामि देवं परमाव्ययन्तं उमापतिं लोकगुरुं नमामि नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि नमामि कल्याणमचिन्त्यरूपं नमामि बीजोदद्बीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि नमामि गौरी प्रियमाव्ययं तं नमामि नित्यं चरमाक्षरं तं नमामि चिद्रूपममे अभावं त्रिलोचनं तं शिरसा नमामि नमामि कारुण्यकरं भवस्य भयंकरं वापि सदा नमामि नमामि दातारमवीप्सितानां नमामि सोमेशमुमेशमादौ नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं शतसद्ययातीतं नमामि तं पापहरं नमामि नमामि विश्वस्य हितेरतं च नमामि रूपाणि बहूनि धत्ते यो विश्वभोक्ता सदसत्प्रणेता नमामि तं विश्वपतिं नमामि यज्ञेश्वरं संप्रतिहव्यकाव्यं तथा गतिं लोकसदाशिवो यः आराधितो यश्च ददाति सर्वं नमामि दानप्रियमीष्टदेवम् नमामि सोमेश्वरं स्वतन्त्रं उमापतिं तं विजयं नमामि नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि नमामि गङ्गाधरमीशमीजं उमाधवं देवधरं नमामि नमाम्यजादीश पुरन्दरादि चुरासुरैरर्चितपादपद्मं नमामि देवी मुखवादनानां
इच्छार्थम चित्रितयम् यच्छा पञ्चामृतैर्गन्धसुधूपदीपै विचित्रपुष्पै विविधैश्च मन्त्रै अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोमहं नमामि। ॐ नमः शिवाय।